नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये भासूर्यस्य रश्मिषु येषामप्सु सतः कृतं तेभ्यः सर्पेभ्यो नमः या इषवो यातु दानानां ये वा वनस्पतिगुम्रणो ये वा वटेषु शेरथे तेभ्यः सर्पेभ्यो नमः निगृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्राया हि सहस्रयुक् अग्निर्विभ्राष्टिवसनः वायुश्वेतसि कतृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्यो गुं सुब्रह्मण्यो गुं सुब्रह्मण्यो ॐ